श्री गुरुभ्यो नमः। दहर विद्या प्रकाशिका अस्मिन् संस्करणे 63तमः 63तमं पृष्ठं वर्तते। तत्र आरम्भः क्रियते। ननु सयेनान् ब्रह्म गमयति इति कार्यब्रह्म प्रापकत्वम् अमानवस्य प्रतीयते। ब्रह्मलोकान् गमयति ते तेषु ब्रह्मलोकेषु इति च उपासकस्य कार्यब्रह्मलोकप्राप्तिः प्रतीयते। तेषां ब्रह्मलोकानां बहुत्वं च विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु इति लोकानां तरतमभावश्च किञ्च देवो भूत्वा देवानप्येति इति च देवबहुत्वं च इति चेत् इतः प्राक् उपासकस्य ब्रह्मलोकप्राप्तिः दहरविद्याफलत्वेन उक्ता। तत्र च दहरोपासनाकाले अनुसन्धेयः मन्त्रः अपि एकः निरूपितः। तन्मन्त्रानुसारेण ब्रह्मलोकमभिसंभवामि भूत्वा शरीरम् अकृतं कृतात्मा ब्रह्मलोकम् अभिसंभवामि इति मन्त्रगतपदं वर्तते इति कृत्वा तत्र शरीरादिकं विहाय इहैव सर्व अनर्थाश्रयं विहाय ध्यानेन कृतात्मा कृतकृत्यः सन् अकृतं नित्यं ब्रह्मलोकम् अभिसंभवामि इति मंत्रार्थः प्रतीयते। परन्तु एतदुपरि इदानीं शंका भवति। दहरविद्यायाम् अपि अर्चिरादिमार्गः उपस्थितो भवति। अर्चिरादिमार्गेण विद्युल्लोकपर्यन्तं प्रापितानाम् उपासकानां ततः अग्रे नयनं ब्रह्मलोकात् आगत्य कश्चित् अमानवः पुरुषः करोति इति निर्दिष्टमस्ति। स एनान् ब्रह्म गमयति इति। तत्र च स एनान् ब्रह्म गमयति इत्यत्र कार्यब्रह्म गमयति इति निर्णीतमस्ति ब्रह्मसूत्रेषु। कार्यं बादरीरस्य गत्युपपत्तेः इत्यधिकरणे। तथा च स एनान् ब्रह्म गमयति इत्युक्ते ब्रह्मशब्देन कार्यं ब्रह्म च ब्रह्मलोके वर्तते। ब्रह्मलोके विद्यमानं ब्रह्मा नाम ब्रह्मा इति अस्माभिः वक्तुं शक्यते। चतुर्मुख ब्रह्मा तं प्रापयति ब्रह्मलोकादेव कश्चित् अमानवः पुरुषः विद्युल्लोकमागत्य एनान् उपासकान्। एवञ्च स एनान् ब्रह्म गमयति इति कार्यब्रह्म प्रापकत्वम् अमानवस्य प्रतीयते। अमानवस्य पुरुषस्य तत्पुरुषो अमानवः स एनान् ब्रह्म गमयति इति वाक्यं वर्तते। अनन्तरं ब्रह्मलोकान् गमयति इति श्रुत्यन्तरे ते तेषु ब्रह्मलोकेषु पराः परावतो वसन्ति इति च श्रुत्यन्तरे नाम बृहदारण्यके वर्तते। अत्र ब्रह्मलोकान् इति बहुवचनं ब्रह्मलोकेषु इति बहुवचनं च श्रूयते। तेन किं ज्ञायते? उपासकस्य कार्यब्रह्मलोकप्राप्तिः प्रतीयते। किञ्च ब्रह्मलोकानां तेषां बहुत्वमपि प्रतीयते। ब्रह्मलोकान् ब्रह्मलोकेषु इति बहुवचन सामर्थ्यात्। बहुषु तेषु ब्रह्मलोकेषु तारतम्यं विद्यते इत्यपि श्रुत्यन्तरेण ज्ञायते। विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु इति लोकानां तरतमभावश्च प्रतीयते। अत्र विश्वतः पृष्ठेषु इत्यस्य विवरणं श्रुत्यैव स्वयं कृतं। सर्वतः पृष्ठेषु इति नाम सर्वतः उपरि वर्तते।
उत्तमेषु लोकेषु अतीव उत्तमं यत् तत् अनुत्तमम् यस्मात् परम् उत्तमं नास्ति तत् अनुत्तमम् इति अत्र विवक्षितम् अनुत्तमशब्दप्रयोगादेव उत्तमा लोकाः बहवः सन्ति ब्रह्मलोकाः इति प्रतीयते एवञ्च लोकानां तारतम्यमपि उत्तमशब्दप्रयोगात् अनुत्तमशब्दप्रयोगाच्च ज्ञायते उत्तमेषु लोकेषु अनुत्तमेषु अत्र पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु इति वर्तते उत्तमेषु लोकेषु अतीव अनुत्तमाः ये लोकाः सन्ति नाम यदपेक्षया अधिकः उत्तमः लोकः न सम्भवति तादृश लोकेषु इति प्रतीयते किञ्च देवो भूत्वा देवानप्येति इति च देवबहुत्वञ्च इदमपि देवान् इति तत्रापि बहुवचनं वर्तते एवञ्च उपास्य देवबाहुल्यमपि प्रतीयते इदं कुत्र वर्तते इत्युक्ते बृहदारण्यके वर्तते देवो भूत्वा देवानप्येति अस्य कः अर्थः वस्तुतः इत्युक्ते उपासकः एतत् शरीरत्यागात् प्रागेव स्वस्मिन् उपास्य देवताभावं साक्षात्कृत्य ततः पश्चादेव अभिमतं लोकं गच्छति इति एवञ्च स्वयं देवभावम् अनुभूय अनन्तरं क्रमेण लोकान्तरं गच्छति तत्र देवभावम् अनुभवति एवं स्थिते ब्रह्मलोकं नित्यं ब्रह्मलोकम् अभिसंभवामि इति यत् उच्यते तथा तु अत्र प्राप्तिः न प्रतीयते फलं न प्रतीयते उपासकानाम् इति शङ्का समाधानमुच्यते उच्यते इदमपि समीचीनं तदपि समीचीनम् इति उभयं समीचीनमेव इति सामञ्जस्यं प्रदर्श्यते सिद्धान्तिना उच्यते मूर्धन्यनाडीयुक्त अर्चिरादि गतिचिन्तनं श्यामाच्छबलं प्रपद्ये इत्यादि मंत्रोक्त ध्यान पुरस्सरम् त्वं वा अहमस्मि भगवो देवते अहं वै त्वमसि इति उक्त प्रकारेण अहंग्रहोपासनं साक्षात्कारपर्यन्तं कृतवतः पूर्वोक्त अधिकारिणः कार्यब्रह्म प्राप्तिः सायुज्यमिति यावत् इदमेव तत्र उक्तमस्ति नाम मूर्धन्यनाडीयुक्त अर्चिरादि गतिचिन्तनम् उपासना काले उपासकस्य यत् फलं ब्रह्मलोके ब्रह्मलोकप्राप्तिः अथ च तस्य यः मार्गः अस्ति देवयानमार्गः तस्य उभयस्यापि चिन्तनं करणीयम् श्रुत्युक्तरीत्या उपासकः अनेन उपासनेन किं फलं प्राप्स्यति केन मार्गेण गत्वा प्राप्स्यति एतद्द्वयमपि चिन्तनीयमस्ति एतच्च अनियमः सर्वासाम् इत्यधिकरणे निरूपितमस्ति इदम् अर्चिरादि गतिचिन्तनम् इति उच्यते पुनश्च श्यामाच्छबलं प्रपद्ये इति यः मन्त्रः उक्तः तादृश मंत्रोक्तार्थस्याप्यनुसन्धानं करणीयम् मंत्रोक्त ध्यान पुरस्सरम् अहंग्रहोपासनं करणीयम् अहंग्रहोपासनम् इत्यस्य अर्थः उच्यते त्वं वा अहमस्मि भगवो देवते अहं वै त्वमसि हे भगवः देवते भगवः इति तु आर्षप्रयोगः भगवन् इत्यर्थे भगवः इति देवते देवता शब्द स्त्रीलिंगः भवति अतः देवते इति अहं त्वमेवास्मि तथा त्वम् अहमेव असि आवयोः अत्यन्तम् अभेदः आवयोः स्वरूपम् एकम् इति अभेदानुसन्धानं च कर्तव्यम् इदमेव अहंग्रहोपासनेषु सर्वत्र विशेषः इति उक्त प्रकारेण अहंग्रहोपासनं कियत्पर्यन्तं कर्तव्यं साक्षात्कारपर्यन्तं कृतवतः एतादृश भावना पुनः पुनः यदा क्रियते तदा तादृश संस्कारः अतिदृढो भवति तादृश संस्कार दृढ संस्कारवशात् अहमेव सः इति साक्षात्कारपर्यन्तम् इयं भावना तम उपासकं नयति एवं साक्षात्कारपर्यन्तं कृतवतः इदमेव उच्यते देवो भूत्वा देवानप्येति अत्रैव तादृश साक्षात्कारो जायते
कृतवतः पूर्वोक्त अधिकारिणः उपासनायाम् अधिकृतस्य कार्यब्रह्म प्राप्तिः कार्यब्रह्म प्राप्तिः फलमुच्यते तैनान् ब्रह्मगमेति तत्र कार्यब्रह्म प्राप्तिः इत्युक्ते सायुज्यम् इति यावत् अहङ्ग्रहोपा तत्र इदं सायुज्यम् इत्युक्ते सायुज्यं मोक्षः एव पुनः सायुज्यं प्राप्तानां पुनरावृत्तिर्नास्ति पुनः कार्यब्रह्मलोकप्राप्ति मात्रं कृत्वा ये पुनरागच्छन्ति तेपि अधिकारिणः सन्ति परन्तु ते के इति उच्यते अहङ्ग्रहोपासकानामेव उपास्य साक्षात्कार रहितानाम् एकम् अहङ्ग्रह व्यतिरिक्तोपासकानां तपश्रद्धेये ह्युपवसन्त्यरण्ये शान्ता विद्वांसो भैक्षचर्यां चरन्तः सूर्यद्वारेण ते विरजाः प्रयान्ति यत्रामृतः स पुरुषो ह्यव्ययात्मा इति श्रुतो वर्तते हि इति शब्दः अत्र न दृश्यते पुरुषो ह्यव्ययात्मा इति मंत्रोक्त अधिकारिणां ब्रह्म एतेपि सन्ति ब्रह्मलोक प्रापक कर्मानुष्ठायिनाञ्च ब्रह्मलोक प्राप्तिः इदानीम् अधिकारी भेदेन सामञ्जस्यम् अत्र उच्यते इदानीं प्रथमं निर्दिष्टाः उत्तमाधिकारिणः ते तु साक्षात्कारपर्यन्तम् उपासनां निर्वर्तितवन्तः अतः तेषां तु ब्रह्मलोकप्राप्ति अनन्तरं तत्रैव सायुज्यं भवति तत्र संशयो नास्ति तत्रैव साक्षात्कारो न जातः परन्तु उपासनां कुर्वन्ति तादृशाः अधिकारिणः अपि सन्ति अहङ्ग्रहोपासकानामेव उपास्य साक्षात्कार रहितानाम् इति ते गृहीताः पुनश्च अहङ्ग्रहोपासनमपि न कृतवन्तः केवलम् उपासनां कृतवन्तः सन्ति अहङ्ग्रह व्यतिरिक्तोपासकानाम् अहङ्ग्रहं विना एतादृशं परमात्मस्वरूपं हृदये ध्यायन्ति उपासनं कुर्वन्ति तादृशाः अपि उपासकाः सन्ति तेषां ब्रह्मलोकप्राप्तिरस्ति वा इत्युक्ते अस्ति तत्र प्रमाणं भवति तपश्रद्धेये ह्युपवसन्त्यरण्ये अत्र अस्मिन् मन्त्रे शान्ता विद्वांसः भैक्षचर्यां चरन्तः तपश्रद्धे ये अनुतिष्ठन्ति तपः वा अथवा श्रद्धापूर्वकम् इति उपासनं वा ये कुर्वन्ति नाम कर्मानुष्ठानं वा कर्मानुष्ठानमपि किञ्चित् ब्रह्मलोकप्राप्तिफलकं स्यात् उपासनासहितं तत् ब्रह्मोपासनमेव भवेत् इति नास्ति तथा च तपश्रद्धेये इत्यादि मन्त्रोक्त अधिकारिणां के भवन्ति ते ब्रह्मलोकप्रापक कर्मानुष्ठायिनां च एवञ्च अहङ्ग्रह व्यतिरिक्त ब्रह्मोपासनां ये कुर्वन्ति ते एके अधिकारिणः पुनश्च ब्रह्मलोकप्राप्त्यर्थं तपादिकं ये कुर्वन्ति तेपि अन्ये अधिकारिणः सन्ति एतेषां सर्वेषामपि ब्रह्मलोकप्राप्तिः भवति तत्र प्राप्त्यनन्तरं च तत्रापि योग्यतया सारूप्य सामीप्य सालोक्यं तत् सारूप्यं सामीप्यं सालोक्यं वा उपासना अधिकारिणां तारतम्येन इदं फलं भवति उक्तञ्च श्रुत्या अत्र किं प्रमाणं श्रुत्या एव उक्तमस्ति एतासामेव देवतानां सायुज्यं सार्ष्टितां समानलोकताम् आप्नोति बृहदारण्यकश्रुतिः अत्र फलत्रयम् अत्र युगपद् निर्दिष्टमस्ति सायुज्यं सार्ष्टिता समानलोकता इति सालोक्यम् इति त्रयमपि एकस्यैव कथं भवति इत्युक्ते उपासनायां यत् तारतम्यमस्ति तत् तारतम्यानुसारेण इदं फलतारतम्यम् इति निरूपितमस्ति उक्तञ्च भाष्यकारेण जगद्व्यापाराधिकरणे तत्र ब्रह्मसूत्रेषु अन्तिमम् अधिकरणं वर्तते जगद्व्यापारवर्जम् इति तस्मिन् अधिकरणे इदं निरूपितं ये सगुणब्रह्मोपासनात् सहैव मनसा ईश्वर सायुज्यं व्रजन्ति सायुज्यपदप्रयोगः वर्तते सगुणब्रह्मोपासनं कुर्वन्ति एते तेनैव उपासनेन किं फलं प्राप्नुवन्ति मनसा सह ईश्वर सायुज्यं व्रजन्ति मनः तेषां भवति ईश्वर सायुज्यं प्राप्नुवन्ति इति अस्ति तत्र सायुज्यम् इत्यस्य कोऽर्थः इति कण्ठरवेण उक्तं सायुज्यं यत् सायुज्यम् उपासनायाः फलमुक्तं तत् सायुज्यमेव अस्माभिः पूर्वं प्रथम उत्तमाधिकारिणां कृते निर्दिष्टम्
इदञ्च सायुज्यं सगुणसायुज्यमेव। यथा उपासनं कृतवन्तः, यथा तेषां साक्षात्कारः अन्ते जातः, तेषां तादृशमेव फलं भवति इति। तत् कथं ज्ञायते? तदपि उक्तं तेनैव। विकारावर्ति च तथा हि स्थितिमाह इति सूत्रव्याख्यानावसरे भाष्यकारैरेव इदमपि उक्तम्। किमस्ति? विकारावर्त्यपि च नित्यमुक्तं पारमेश्वरं रूपम् अस्ति। न केवलं विकारमात्रगोचरं सवितृमण्डलाध्यधिष्ठानं, तथा हि अस्य द्विरूपां स्थितिम् आह आम्नायः। तावानस्य महिमा ततोऽज्यायांश्च पूरुषः। पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि इत्येवमादिः। अत्र एवं वर्तते। विकारावर्ति च तथा हि स्थितिमाह इति सूत्रं जगद्व्यापाराधिकरणे एव आगतं। तस्य कः अभिप्रायः, किमर्थम् इदं सूत्रम् आगतम् इति अस्माभिः चिन्तनीयम्। ये सगुणब्रह्मोपासकाः सगुणब्रह्म सायुज्यं प्राप्नुवन्ति इति निर्देशः अस्ति श्रुतौ। तत्र सगुणब्रह्मसायुज्यम् इत्युक्ते साक्षात् सगुणमेव निर्गुणम् इति कृत्वा तेषामपि सायुज्यमेव प्राप्तं, मोक्ष एव लब्धः इति कृत्वा सगुणब्रह्मोपासकानां निर्गुणब्रह्मज्ञानिभ्यः फलविशेषः कोऽपि नास्ति इति शङ्का भवेत्। सगुणब्रह्मोपासनं वा भवतु, निर्गुणब्रह्मात्मसाक्षात्कारो वा भवतु, उभयत्रापि सायुज्यमेव भवति इति कृत्वा फलभेदो नास्ति इति शङ्कायाम् उच्यते। तथा न अत्र फलभेदः अस्ति। यद्यपि एकमेव ब्रह्म सगुणं निर्गुणं च, तथापि ब्रह्मणः सगुणं यद् रूपमस्ति तद्रूपं रूपतां प्राप्नुवन्ति एते उपासकाः। अस्तु, तादृशं रूपद्वयं ब्रह्मणः अस्ति इत्यत्र किं प्रमाणं? तदा सूत्रम् आयाति। विकारावर्ति च तथा हि स्थितिमा। विकारावर्ति, सगुणम् इत्युक्ते तद् विकारसम्बन्धि रूपं परमात्मनः। निर्गुणं तु विकार अवर्ति, विकार असम्बद्धं रूपम्। इदं रूपद्वयमपि श्रुत्या उच्यते। तथा हि स्थितिमाह। तथा हि स्थितिमाह इत्यत्र सूत्रकारेण तावानस्य महिमा ततोऽज्यायांश्च पूरुषः इति श्रुतिः निर्दिष्टा। तत्र तावानस्य महिमा ततोऽज्यायांश्च पूरुषः इत्युक्ते पादोस्य सर्वाभूतानि तावानस्य महिमा इति यत् उक्तं तदेव उत्तरार्धे विव्रियते। सर्वाभूतानि, सर्वं जगत् स्वीक्रियताम्, सम्पूर्णः प्रपञ्चः अस्य परमात्मनः एकः अंशः। पादोस्य सर्वाभूतानि नाम प्रपञ्चः अस्माकं दृष्ट्या अतीव महान् दृश्यते, परन्तु परमात्मा ततोपि ज्यायान् वर्तते। यतः अयं महान् इति प्रतीतः प्रपञ्चः सर्वोऽपि परमात्मनः कश्चित् अंशः एव भवति। कञ्चित् अंशं व्याप्नोति, न तु समग्रं परमात्मानं व्याप्नोति। तथा च विकारशब्देन जगत् स्वीक्रियतां। तादृश जगदन्तर्गतं जगत्सम्बन्धिरूपं यद् अस्ति तद् विकारवर्ति परमात्मनः रूपं। ततो अतिरिक्तम् इति वस्तुतः धर्मिभेदः नास्ति। त्रिपादस्यामृतं दिवि इति उच्यमानं यत् परमात्मनः रूपं वर्तते तत् विकार अवर्ति, विकार असम्बद्धम्। तद्दिवि स्वप्रकाशे स्वरूपे स्थितं, तत्र विकारस्य सम्बन्धो नास्ति इति अस्मिन् मन्त्रे निर्दिश्यते। तेन किं ज्ञायते? एकस्यैव ब्रह्मणः विकारसम्बन्धि किञ्चित् रूपं तद् अस्माभिः सगुणं रूपम् इति उच्यते। विकार असम्बन्धि रूपं तत् निर्गुणं रूपम् इति उच्यते। एवं स्थिते पादोस्य विश्वाभूतानि इति इदानीं ये सगुणोपासकाः भवन्ति ते अपि इदमेव परं ब्रह्म प्राप्नुवन्ति, परन्तु स्वकीय उपासनानुरूपेण तस्य सगुणं रूपं तत्सायुज्यं प्राप्नुवन्ति, न तु निर्गुणसायुज्यम् इति अत्र निरूप्यते।
न च तत् निर्विकाररूपम् इतरालम्बनाः प्राप्नुवन्तीति शक्यं वक्तुम् अतत्क्रतुत्वात् तेषाम्। तद्यत् इदानीम् अस्मिन् श्रुतिवाक्ये निर्विकारं विकार आवर्ति यद् रूपं निर्दिष्टं तत् एते सगुणोपासकाः न प्राप्नुवन्ति। किमर्थं न प्राप्नुवन्ति इति कुतः उच्यते इत्युक्ते अतत्क्रतुत्वात् तेषाम्। क्रतुः नाम अत्र उपासना। यथा क्रतुरस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति इति एका श्रुतिः। सा श्रुतिः एकां व्याप्तिं बोधयति। पुरुषः यादृशं रूपं चिन्तयति तथैव एतज्जन्म समाप्त्यनन्तरं तादृशं रूपमेव प्राप्नोति। क्रतुः उपासना। एवञ्च यथा यथा उपास्ते उपास्ते पुरुषः तत्तद् रूपमेव फलत्वेन सः प्राप्नोति। तर्हि एते सगुणतया एव ब्रह्म उपासितवन्तः इति कृत्वा तत्फलमपि सगुणब्रह्मप्राप्तिरेव स्यात्। तदा एव यथा यथा इति न्यायः भवेत्। एवं यथा क्रतुरस्मिन् लोके पुरुषो भवति तथेतः प्रेत्यो भवति, अयं तत्क्रतुन्यायः सङ्गच्छेत। सगुणस्य उपासनं कुर्वन्ति, प्राप्तिस्तु निर्गुणस्य इत्युक्ते इदं वैयधिकरण्यं भवति, तत्कृतन्यायविरोधः भवेत्। अतश्च यदा एवं द्विरूपे परमेश्वरे निर्गुणं रूपम् अनवाप्य सगुणा एव तिष्ठन्ति इति वर्तते, परन्तु अत्र भाष्यं किञ्चित् अन्यथा वर्तते इति अहं चिन्तयामि। भाष्यवाक्यं किञ्चित् अन्यथा वर्तते, दृष्ट्वा वदामि। आम्, अत्र अस्ति मया लब्धमिदम्। अत्र किं वर्तते? अतत्कृतत्वात् तेषाम् इदं तु जातम्। अतश्च यथैव द्विरूपे परमेश्वरे निर्गुणं रूपम् अनवाप्य सगुणे एव अवतिष्ठन्ते, एवं सगुणेऽपि निरवग्रहम् ऐश्वर्यम् अनवाप्य सावग्रहे एव अवतिष्ठन्ते इति द्रष्टव्यम् इति भाष्यानुपूर्वी वर्तते। अपेक्षितांशः अत्र स्वीकृतः तावदेव। सम्पूर्णं भाष्यं नोद्धृतम् इति मन्ये। एतावदेव अपेक्षणीयं। सगुणसायुज्यम् एते प्राप्नुवन्ति। तदा सगुणसायुज्यं प्राप्नुवन्ति इत्यत्र इदं प्रमाणं भवति। यदा एवम् इति अस्ति अत्र, तत्र तु यथैव इति आसीत् द्विरूपे परमेश्वरे, परन्तु यदैवम् इति पाठः न समीचीनः इति भाति। यदा इत्युक्ते पुनः तदा इति एकम् आवश्यकं किल पदं, तन्न लभ्यते। अतः अहं चिन्तयामि इदं वाक्यं त्रुटितं, भाष्यानुसारेण शोधनीयम् इति। द्विरूपं वर्तते, परमेश्वरस्य रूपद्वयं वर्तते, तत्र निर्गुणं रूपम् अनवाप्य, यस्मात् एते सगुणध्यातारः, सगुणस्य ध्यातारः, तस्मात् सगुणं रूपं प्राप्नुवन्ति, सगुण एव तिष्ठन्ति, सगुणाः एव तिष्ठन्ति इति अस्ति। अस्तु, चिन्ता न भवति, तदपि योजयितुं शक्यते। एते सगुणाः एव भवन्ति इति अस्ति। तथा च किं जातम्? उपासकानाम् ईश्वरभावः, सगुणेश्वरभावः भवति इति अत्र पर्योसितम्। एवं भोगमात्रसाम्यलिङ्गाच्च इति सूत्रव्याख्यानावसरे तेनो एतस्यै देवतायै सायुज्यं सलोकताञ्जयति इति श्रुतिः उदाहृता भाष्ये। इदमपि तस्मिन्नेव अधिकरणे सर्वं वर्तते। अनेन उपासकस्य सालोक्यमपि अस्ति इति सूचितम्। अत्र श्रुतौ सायुज्यं सलोकताञ्जयति इति अस्ति। एवञ्च सायुज्यं सालोक्यं द्वयमपि अस्ति, परन्तु एकस्यैव द्वयम् इति न। कस्यचित् उपासकस्य सायुज्यं, कस्यचित् उपासकस्य सालोक्यं, समानलोकता भवति। उपासनायां भवति तारतम्यम् इति कृत्वा इति सूचितम्। एवञ्च किं जातं?
सर्वेषां ब्रह्मलोकप्राप्तिः अस्ति चेदपि तत्र सायुज्यं केषाञ्चित्, सालोक्यमात्रं केषाञ्चित्, सारूप्यं केषाञ्चित्, एवं रीत्या क्रमेण तत्र वैषम्यं वर्तते एव ब्रह्मलोकप्राप्ति अनन्तरमपि। एवं लोकबहुत्वं ब्रह्मलोकान् इति वर्तते खलु, तदपि विवक्षितमिति। लोकबहुत्वं, लोकानां तारतम्यं च अनावृत्तिसूत्रव्याख्यानावसरे सूचितं। भाष्यकारैः अनावृत्तिशब्दात् अनावृत्तिशब्दा इति अन्तिमं सूत्रं शास्त्रस्य, तत्र इदं सूचितं। कथं सूचितं? नन्वेवं सति सातिशयत्वात् अन्तवत्वम् ऐश्वर्यस्य स्यात्। एवं शङ्का। इतः ब्रह्मलोकं प्राप्य ऐश्वर्यमेव ये उपभुञ्जते उपासकाः, तेषाम् इदानीम् ऐश्वर्यम् अन्तवत्वं स्यात्, अन्तवत् स्यात्। नाम तस्यापि ऐश्वर्यस्य कदाचित् क्षयः स्यात्, पुनरावृत्तिश्च भविष्यति। एवञ्च सातिशयत्वं यत्र वर्तते तत्र सर्वत्रापि अनित्यत्वम् इति व्याप्तिः अस्माभिः दृश्यते। एवञ्च ऐश्वर्ये इदानीं तारतम्यमपि अस्ति तत्र उपासकानां ब्रह्मलोकगमने सति, तत्र फलेपि तारतम्यमस्ति इति कृत्वा तत्र अन्तवत्वम् आयास्यति। ततश्च तेषाम् आवृत्तिः प्रसज्येत इति शङ्कया अन्तिमं सूत्रं भाष्यकारैः अवतारितम् इति। इत्यतः उत्तरं भगवान् बादरायणः आचार्यः पठति अनावृत्तिशब्दात् अनावृत्तिशब्दात् इति। अनेन सूत्रेण शङ्कायाः समाधानं क्रियते। नाडीरश्मिसमन्वितेन, तदनन्तरम् इदं भाष्यमेव वर्तते। नाडीरश्मिसमन्वितेन अर्चिरादिपर्वणा देवयानेन पथा ये ब्रह्मलोकं शास्त्रोक्तविशेषणं गच्छन्ति, यस्मिन् अरञ्च ण्यञ्च अर्णवौ, अरश्च ण्यश्च इति अस्ति, एकवारं पश्यामः। अरञ्च ण्यश्च द्वितीयान्ततया निर्देशः अस्ति इति भाति, यस्मिन् अत्र कथं वर्तते? अत्र तु यस्मिन् अरश्च हवै ण्यश्चार्णवौ ब्रह्मलोके तृतीयस्याम् इतो दिवि। श्रुतौ एवमेव वर्तते, अरश्च हवै ण्यश्च इत्येव वर्तते। अतः पुल्लिङ्गनिर्देशः करणीयः, किञ्च प्रथमा एकवचनमेव। इदमपि शोधनीयम् इत्येव भाति। यस्मिन् अरश्च ण्यश्च अर्णवौ ब्रह्मलोके तृतीयस्याम् इतो दिवि, यस्मिन् ऐरम्मदीयं सरः, यस्मिन् अश्वत्थः सोमसवनः, यस्मिन् अपराजितापूर्ब्रह्मणः, यस्मिंश्च प्रभुविमितं हिरण्मयं वेश्म, यश्च अनेकधा मन्त्रार्थवादादिप्रदेशेषु प्रपञ्च्यते, तं ते प्राप्य न चन्द्रलोकादिव भुक्तभोगाः आवर्तन्ते इति प्रतिज्ञा। अत्र ब्रह्मलोकस्य बहुधा विशेषणानि अत्र दत्तानि। प्रथमतः उपनिषत्सु अथवा छान्दोग्योपनिषदि ब्रह्मलोकस्य यादृशं वर्णनं तत्सर्वं कृत्वा, अनन्तरं मन्त्रार्थवादादिप्रदेशेषु यथा यथा अस्य वर्णनं वर्तते तदपि सर्वम् अत्र सङ्ग्राह्यम् इति भाष्यकारैः सूचितमस्ति। तत्र किं किम् अत्र वर्तते वर्णनं? नाडीरश्मिसमन्वितेन अर्चिरादिपर्वणा देवयानेन पथा ये गच्छन्ति। तत्र एवं वर्तते, दहरविद्यायाम् एवम् अस्माभिः द्रष्टुं शक्यते। यदा उपासकः मूर्धन्यनाड्या बहिरागच्छति तदा झटित्येव तत्र मूर्धन्यनाड्यां सूर्यस्य नाम आदित्यस्य रश्मयः प्रविष्टाः सन्ति। एवञ्च तैः रश्मिभिः अयं क्षणेनैव स यावत् क्षिप्येन्मनः तावद् आदित्यं गच्छति इति बहिरागत्य उत्क्रान्त्यनन्तरं झटित्येव आदित्यलोकं प्राप्नोति। यः मूर्धन्यनाड्या
निष्क्रामति इति वर्णनं वर्तते। तदेव उच्यते नाडीरश्मि समन्वितेन अर्चिरादि पर्वणा। एवञ्च अयम् अर्चिरादि पथ पथ इत्यस्य इदं पथः विशेषणमिदं। पन्थः ईदृशः वर्तते यत्र नाडीरश्मि सम्बन्धो वर्तते, अर्चिरादि पर्वाणि सन्ति, तादृशे तस्य देवयान इति नाम। तादृशेन पथा ये ब्रह्मलोकं शास्त्रोक्तविशेषणं गच्छन्ति। तत्र ब्रह्मलोकं गच्छन्ति, ब्रह्मलोकं कीदृशो वर्तते इत्युक्ते तत्र शास्त्रोक्तविशेषणम् इति उक्तं। शास्त्रोक्तविशेषणं किं तदेव अग्रे प्रदर्श्यते। यस्मिन् अरश्च न्यश्च अर्णवौ। तत्र ब्रह्मलोके अरः न्यः इति द्वौ अर्णवौ समुद्र सदृशौ स्तः। ब्रह्मलोके तृतीयस्याम् इतो दिवि। तत्रापि इतः तृतीयस्यां दिवि इति अस्ति। तत्र भूमिः अन्तरिक्षं ततो अग्रे द्यौः इति उच्यते। तत्र द्यौः इति द्युलोकस्य परिमाणं त्रेधा विभागपक्षे ब्रह्मलोकान्तं भवति। अतः तृतीयस्याम् इतो दिवि इति ब्रह्मलोकोऽपि निर्देष्टुं शक्यते। यद्यपि अयमन्यत्र वर्तते, स्वर्गलोकः न भवति, बहवः लोकाः सन्ति, तथापि दिवि इति निर्देशः सङ्गच्छते लोकस्य सप्तधा विभागः इति एकः पक्षः, लोकानां त्रेधा विभागः इति एकः पक्षः, त्रिधा लोकविभागपक्षे इदं सङ्गच्छते। तृतीयस्याम् इतो दिवि यस्मिन् ऐरं मदीयं सरः। इरा अन्नं तद्विकारभूतम् इति कृत्वा ऐरं, मदं सम्पादयति इति कृत्वा मदीहर्षे हर्षं सम्पादयति इति कृत्वा मदकरम्, एतादृशं किञ्चित् सरः वर्तते तस्मिन् ब्रह्मलोके। यस्मिन् अश्वत्थः सोमसवनः। तत्र अश्वत्थवृक्षः कश्चन वर्तते, ततः सोमरसः आयाति, सोमरसनिस्रवः भवति। यस्मिन् अपराजिता पूर्ब्रह्मणः। तस्मिन् लोके ब्रह्मणः एकं पुरम् अस्ति, पूः, यत्र शत्रवः नैव आगतवन्तः। यानेन ज्ञायते स्वर्गलोकः इति यः लोकः अस्ति तत्र तु असुराः तदा तदा आगत्य स्ववशं नयन्ति, परन्तु ब्रह्मलोके एतादृशः क्लेशः नास्ति। अपराजिता पूर्ब्रह्मणः। यस्मिंश्च प्रभुविमितं हिरण्मयं वेश्म। तत्र प्रभुना नाम लोकाधिपतिना ब्रह्मणा स्वस्य कृते एकं हिरण्मयं वेश्म, स्वर्णमयं वेश्म निर्मितमस्ति। एवं रीत्या ब्रह्मलोके ब्रह्मणः स्थानस्य वर्णनम् उपनिषदि कृतं वर्तते। एतदपेक्षयापि अधिकवर्णनानि लब्धुं शक्यन्ते। यश्च अनेकधा मंत्र अर्थवादादि प्रदेशेषु प्रपञ्चते। तादृशं तं ब्रह्मलोकं ते प्राप्य न चन्द्रलोकादिव भुक्तभोगाः आवर्तन्ते। अत्र तु स्वर्गलोकं गत्वा भुक्तभोगाश्चेत्, भोगः समाप्तश्चेत् पुनरागच्छन्ति। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं ब्रह्मलोके नास्ति, न पुनरावर्तन्ते। कुतः? तयोर्ध्वमायन् अमृतत्वमेति तेषां न पुनरावृत्तिः। एतेन प्रतिपद्यमानाः इमं मानवमावर्तं नावर्तन्ते। ब्रह्मलोकमभिसम्पद्यते न च पुनरावर्तते। एकैव श्रुतिः इयं। ब्रह्मलोकमभिसम्पद्यते न च पुनरावर्तते इति पृथक् पृथक् निर्देशः अस्ति। एकमेव श्रुतिवाक्यमिदम्। इत्यादि शब्देभ्यः अनावृत्तिः शब्दात् सूत्रव्याख्यानमिदम्। यस्मात् श्रुत्या उक्तं चेत् अस्माकं संशयस्य अवकाशो नास्ति। एते न पुनरावर्तन्ते। कथं? तयोर्ध्वमायम् आयन् अमृतत्वमेति। इदानीं नाडीरश्मि समन्वितेन मार्गेण गताः इति उक्तं किल। शतञ्चैका च हृदयस्य नाड्यः तासां मूर्धानमभिनिसृतैका तयोर्ध्वमायन् अमृतत्वमेति। एवञ्च मूर्धन्यनाड्या निर्गत्य ब्रह्मलोकं प्राप्तानां पुनरावृत्तिर्नास्ति। तेषां न पुनरावृत्तिः इति च साक्षात् बृहदारण्यकश्रुतिरस्ति। एतेन प्रतिपद्यमानाः नाम देवयानमार्गेण ये गच्छन्ति ते पुनः नागच्छन्ति, मानवमावर्तं नावर्तन्ते। ब्रह्मलोकम् अभिसम्पद्यते न च पुनरावर्तते इति छान्दोग्यश्रुतिः। एवञ्च स्वयं श्रुतिरेव यदा वदति तेषां पुनरावृत्तिर्नास्ति, तर्हि कार्यब्रह्मलोकं गतानाम् अन्तवत्वम् आशङ्कितुं न शक्यते।
इदानीं प्रश्नः भवति ऐश्वर्यं तर्हि नित्यं वा? ऐश्वर्यस्य अन्तवत्वं तत्तु सातिशयत्वात् ब्रह्मलोके एतेषाम् ऐश्वर्यस्य साम्यं नास्ति। तत्र उपासनानुसारेण तारतम्यं वर्तते एव। एवञ्च यत्र तारतम्यं वर्तते तत् सातिशयं तच्च अन्तवत् इत्यत्र विप्रतिपत्तिः अस्माकं नास्ति। अन्तवदेव ऐश्वर्यं, परन्तु आवृत्तिर्नास्ति। किमर्थम् आवृत्तिर्नास्ति? तत्रैव उत्पन्नसाक्षात्काराः सन्तः एते निर्गुणब्रह्म प्राप्नुवन्ति, नाम साक्षात् परममुक्तिं गच्छन्ति इति कृत्वा पुनर्नावर्तन्ते इति अभिप्रेतम्। तदेव उच्यते अन्तवत्वेऽपि तु ऐश्वर्यस्य यथा अनावृत्तिः तथा वर्णितम्। इदं पूर्वमेव वर्णितं कार्यात्यये तदध्यक्षेण सह अतः परमभिधानात् इत्यत्र इति सूत्रं वर्तते। अस्य सूत्रस्य कोऽर्थः इत्युक्ते तदपि अत्रैव उच्यते। कार्यशब्देन कार्यं ब्रह्म, ब्रह्मलोकस्य यः अधिपतिः ब्रह्मा सः अत्र कार्यशब्देन विवक्षितः। तस्य आयुः परिमाणं परार्धद्वयम्। तत्र परार्धद्वयम् आयुः समाप्यते चेत् तदानीं ततः परं तस्य मुक्तिः भवति। तदा तु कार्यब्रह्मलोकः समग्रः नष्टो भवति। तस्मिन् काले ये उपासकाः तत्र स्थिताः सन्ति ते सर्वेपि तेन सहैव मुक्ता भवन्ति इति अस्ति। कथं मुक्ता भवन्ति? तत्रैव उत्पन्नसाक्षात्काराः। तत्र साक्षात्कारः तेषामपि भवति। जीवन्मुक्तरूपेण कञ्चित् कालं स्थित्वा यदा कार्यब्रह्मणः अत्ययः भवति विदेहमुक्तिकालः, तस्मिन् काले एतेपि मुक्तिं प्राप्नुवन्ति। तच्च तत्रैव एकं वाक्यम् उदाहृतं तत्र ज्ञायते। तत्र हि ब्रह्मणा सह ते सर्वे सम्प्राप्ते प्रतिसञ्चरे परस्यान्ते कृतात्मानः प्रविशन्ति परं पदम् इत्युक्तम्। अस्मिन् स्मृतिवाक्ये कृतात्मानः साक्षात् कृतात्मानः इति व्याख्यानं वर्तते। एवञ्च आत्मसाक्षात्कारं प्राप्य मुक्ता भवन्ति तत्रत्याः, अतएव नागच्छन्ति। एवञ्च तेषाम् ऐश्वर्यम् अन्तवद् भवतु नाम, परन्तु पुनरागमनं तु नास्ति। तत्रैव तेषाम् आत्मसाक्षात्कारेण मोक्षो जायते, अविद्यानिवृत्त्या मोक्षः इत्युक्तम्। अत्र मंत्र अर्थवादादि इति आदिशब्देन अत्र अनेकधा मंत्र अर्थवादादिषु प्रपञ्चते इति अस्ति। अत्र आदिशब्देन इतिहासपुराणादयो गृह्यन्ते। इदानीं कस्यचित् शङ्का, ननु आदिशब्देन इतिहासपुराणादयः उक्ताः इति कथम् अवगन्तुं शक्यते? शङ्का। तत्र किं शङ्कायाः किञ्चित् बीजं वक्तुं शक्यते। यत्र इतिहासः पुराणम् इति उपनिषत्सु निर्दिश्यते बृहदारण्यके अन्यत्र वा, तत्र सर्वत्रापि भाष्यकारैः वेदे एव कश्चन भागः इतिहासशब्देन गृहीतः, कश्चित् भागः पुराणशब्देन गृहीतः। एवञ्च इदं यत् महर्षिप्रणीतं पुराणं वा महाभारतादि इतिहासग्रन्थो वा तत्र न स्वीकृतः अस्ति। तत्र अस्य भूतस्य निश्वसितमेतत् यजुर्वेदो यजुर्वेदः सामवेदो सर्वाङ्गिरसः इतिहासः पुराणम् इत्येवं बहुदीर्घ लिस्ट् तत्र वर्तते। तत्र इतिहासः पुराणम् इत्यादि शब्दाः वेदस्यैव कञ्चित् भागं प्रतिपादयन्ति इति व्याख्यातं भाष्यकारैः। एवञ्च प्रसिद्ध इतिहासपुराणादीनाम् अत्र आदिशब्देन ग्रहणं कथं स्यात् इति शङ्का। समाधानमुच्यते, तदपि स्वीकर्तुं शक्यते। उच्यते देवताधिकरणादिषु भाष्यकारेण गन्धर्वेण उक्तत्वात् प्रसिद्ध इतिहासपुराणादीनामपि प्रमाणत्वेन स्वीकारः भाष्यकारैः कृतः अस्ति। तत्र हि इदं भाष्यं मन्त्रार्थवाद इतिहासपुराणलोकेभ्यः देवतादीनां विग्रहवत्वावगमात् देवताधिकरणे इदमस्ति। तर्हि मन्त्रः अर्थवादः इत्युक्ते इदं सद्वयं वेदे इतिहासपुराणलोकः अपि गृहीतः। लोकशब्देन किं गृहीतम् इत्युक्ते लोके शिल्पशास्त्रादिकं वर्तते खलु, तदपि प्रमाणत्वेन गृहीतं। यमं दण्डहस्तं लिखन्ति, चित्रलेखनादिकमपि प्रमाणत्वेन स्वीकृतं। दण्डहस्तं लिखन्ति, वरुणं पाशहस्तम्, एवञ्च चित्रलेखकाः ये भवन्ति ते अपि प्रमाणभूताः। अत्र विग्रहवत्वं देवतानां वर्तते इत्यत्र इति भाष्यकारैः तत्र इदमपि सर्वं प्रमाणत्वेन स्वीकृतमेव। तथा च इतिहासपुराणादिषु ब्रह्मलोकः अनेकत्वेन तरतमभावेन च वर्णितः। एवञ्च ब्रह्मलोकाः इति अस्ति खलु, ब्रह्मलोके बहवः अवान्तरभेदाः सन्ति।
एवञ्च ब्रह्मलोकप्रतिपादकौ मन्त्रार्थवादौ श्यामाच्छबलं प्रपद्ये इति आरश्च हवैण्यश्चार्णवौ अत्र सम्यगस्ति आरश्च हवैण्यश्चार्णवौ इति च पूर्वमेव प्रदर्शितौ पूर्वमेव अस्ति भारतनामके इतिहासे महाभारतम् अस्माकं प्रसिद्धं महाभारतं तत्रापि महाभिष गंगादि चरित्रवर्णनं ब्रह्मलोके प्रसिद्धमेव तत्र महाभिषः इति कश्चित् राजर्षिः सः एव तत्र ब्रह्मलोके कञ्चित् अपराधं कृतवान् इति शापेन शान्तनुः जातः इति अस्ति एवञ्च गङ्गादिचरित्रवर्णनं तु ब्रह्मलोके प्रसिद्धमेव शिवरहस्य नामके इतिहासे तृतीय अंशादौ एवं श्रुतौ ब्रह्मलोकत्वेन वर्णित ब्रह्म विष्णु शिवलोकादीनाम् अतिशय विशेषः तेषां तरतमभावश्च बहुधा प्रपञ्चितः एवञ्च तत्र द्रष्टव्यं मया न दृष्टमस्ति शिवरहस्य ग्रन्थे सः इतिहासग्रन्थः वर्तते पुराणग्रन्थोऽपि तत्र तृतीयांशादौ अयं विषयः द्रष्टव्यः अस्ति एवञ्च तत्र किं वर्णितमस्ति ब्रह्मलोकः एव ब्रह्मलोकशब्देन सर्वमुच्यते परन्तु तत्र ब्रह्मलोकः विष्णुलोकः शिवलोकः सर्वमपि वर्तते सर्वे लोकाः सन्ति अतिशयः अपि वर्तते लोकानां तरतमभावोऽपि वर्तते इति बहुधा प्रपञ्चितम् पुराणेषु स्कान्द शिवधर्मोत्तरादिषु पुराणेषु ब्रह्मलोकातिशयः तेषां तरतमभावश्च वर्णितो दृश्यते तत्राप्यस्ति तथा हि स्कान्दे सूतसंहितायाम् इदानीम् इतः प्रभृति किञ्चित् आरभ्यते पुराणे कथं वर्तते ब्रह्मलोके तारतम्यं कुत्र निरूपितमिति सूतसंहितायां मुक्तिखण्डे तृतीयाध्याये देवलोकाद्यपेक्षया ब्रह्मलोकस्य उपरि भावः सर्वेभ्यः देवगन्धर्वादिलोकेभ्यः उपरि वर्तते अयं ब्रह्मलोकः तत्रापि अवान्तरविभागः तस्मिन् ब्रह्मलोकेऽपि सर्वे ब्रह्मलोकाः परन्तु अवान्तरविभागाः सन्ति इति निरूपितं तत्र हि हिरण्यगर्भलोकापेक्षयापि विष्णुलोकस्य उपरि भावः तल्लोकापेक्षया रुद्रलोकस्य सह प्रतीयते एवञ्च तत्र इदं सूतसंहितायाम् अस्ति मयापि दृष्टमस्ति हिरण्यगर्भलोकापेक्षया विष्णुलोकः उपरि वर्तते तदपेक्षयापि रुद्रलोकः उपरि वर्तते तत्र शिवमाहात्म्यं विशेषेण वर्ण्यते इति कृत्वा एवमेव निर्देशः वर्तते सूतसंहितायां प्रतीयते सः नाम उपरि भावः प्रतीयते तस्मिन् अध्याये हि तत्रत्याः श्लोकाः अत्र उद्ध्रियन्ते यः पुमान् देवदेवेशं त्रिनेत्रं चन्द्रशेखरं उमार्धविग्रहं शुद्धं नीलग्रीवं महेश्वरं ब्रह्म विष्णु महेशानैरुपास्यं गुणमूर्तिभिः उपास्ते यः पुमान् उपास्ते तस्य विज्ञानं जायते पारमेश्वरम् यः देवदेवेशं त्रिनेत्रं चन्द्रशेखरं उमार्धविग्रहं शुद्धं नीलग्रीवं महेश्वरम् उपास्ते अथ च तद् सः महेश्वरः ब्रह्मविष्णुमहेशानैः गुणमूर्तिभिः उपास्य वर्तते तादृशम् उपास्यत्वेन अयम् उपास्ते तस्य पारमेश्वरं ज्ञानं नाम मोक्षहेतुभूतम् आत्मसाक्षात्काररूपं ज्ञानं भवति इति उमासहायादिविशिष्टमूर्तिम् अहङ्ग्रहेण उपासीनस्य एवञ्च यादृश ध्यानार्थं यत् मूर्तिरूपं प्रदर्शितं तद्रूपेण ध्यानं कृत्वा सोऽहम् इति अहङ्ग्रहेण उपासनां यः करोति तस्य उपासीनस्य तत् साक्षात्कारद्वारा सगुणसायुज्यं प्राप्तस्य सगुणसायुज्यं प्रथमतः फलं लभ्यते यतः सगुणोपासकः इति कृत्वा परन्तु क्रमात् निर्गुणशिवसायुज्यप्रापकं निर्गुणशिवज्ञानं जायते तत्रैव ब्रह्मलोके एव निर्गुणशिवसायुज्यप्रापकं यद् ब्रह्मज्ञानं नाम निर्गुणशिवज्ञानं निर्गुणशिवशब्देन तत्र उच्यते ब्रह्म तज्ज्ञानं जायते इति उक्त्वा इदमेव उक्तं पारमेश्वरं विज्ञानं जायते इति तदनन्तरं किमस्ति अथवा चित्तकालुष्यात् शिवसारूप्यम् अच्युतं लब्ध्वा भुक्त्वा महाभोगान् अन्ते विज्ञानमैश्वर इत्यादिना अत्र ब्रह्मलोकं गतस्य चित्ते किञ्चित् कालुष्यं स्यात् नाम ऐश्वर्यं
सर्वं मया अनुभवितव्यम् इति इच्छादिकं स्यात्। तदा सः किं करोति, तस्य किं लभते, शिवसारूप्यम् अच्युतम्। पूर्वं सायुज्यमुक्तम्, इदानीं तु सारूप्यम्। सारूप्यम् इति यदा उच्यते तदा तु अयं तद्रूप तेन अस्यापि तादृशमेव एकं शरीरं लभ्यते, रूपं भवति। तद् भुक्त्वा तत्र महाभोगान् भुक्त्वा तल्लब्ध्वा महाभोगान् भुक्त्वा अन्ते विज्ञानम् ऐश्वरम्। तत्रापि पुनरावृत्तिः नास्ति। तत्र पुनः ऐश्वरं ज्ञानं नाम तदेव तत्त्वज्ञानं भवति, अनन्तरं नावर्तते, मुक्तिं प्राप्नोति इत्यादिना चित्तपाकानुगुण्येन शिवलोकस्थित भोगेच्छावतः। तत्र शिवलोके किमपि अस्ति, तस्य सुखस्य भोगः करणीयः इति यस्य इच्छा वर्तते, तस्य शिवसारूप्यं प्राप्य तेन भोगान् भुक्त्वा अन्ते शिवज्ञानमपि प्राप्नोति इति च उक्त्वा इदमपि तत्र वर्णितम्। पश्चात् यशिवं गुणमूर्तीनाम् इत्यादि रुद्रसारूप्यम् अन्यद्वा सायुज्यं विद्यया आप्नुयात् इत्यन्तेन ग्रन्थेन अधिकारादि आनुगुण्येन सारूप्य सालोक्यादिकमुक्त्वा एवं फलभेदः तत्र उक्तः। एतत्तु अस्माभिः तस्मिन् ग्रन्थे एव द्रष्टुं शक्यते। उक्त्वा अनन्तरम् अथवा विष्णुलोकादीन् अवाप्य इदं प्रकारान्तरम्। पूर्वं शिवलोके एव नानाविध तारतम्यमुक्तम्, इदानीं किमुच्यते, विष्णुलोकादीन् अवाप्य तत्र गत्वा महाभोगान् अवाप्य कमलेक्षण पृथिव्यां जायते शुद्धे ब्राह्मणानां कुले नरः इति शिवलोकप्राप्त्यनन्तरं रागादियुक्तस्य पुरुषस्य विष्णुलोके आगत्य भोगान् भुक्त्वा आदिशब्देन प्रजापति इन्द्रादिलोकानपि आगत्य तेष्वपि भोगान् भुक्त्वा अनन्तरं भूमौ सत्कुले जायते इति उक्तम् इति निरूपणे बहुदीर्घं वाक्यमस्ति। किमस्ति, अयं शिवलोकं गच्छति, शिवलोके भोगान् भुङ्क्ते, परन्तु मुक्तिः अस्य नास्ति। यतः तदर्थमयं न गतः, मोक्षेच्छया सः न शिवलोकं गतः अस्ति, किन्तु भोगेच्छया एव। तदानीं सः किं करोति, तत्र अधिकारानुगुण्यं किमपि भोगादिकं भुक्त्वा तदनन्तरं विष्णुलोकादीन् अवाप्य अधस्थितान् लोकान् क्रमेण अवतरति। शिवलोकात् विष्णुलोकम् आगच्छति, विष्णुलोकेऽपि तस्य अतीव सम्माननं भवति, तत्रापि भोगान् भुङ्क्ते। ततः अधः देवलोकादिकमपि आगच्छति। तत् कथं ज्ञायते, महाभोगान् अवाप्य कमलेक्षण पृथिव्यां जायते। शिवलोकप्राप्ति अनन्तरं रागादियुक्तस्य पुरुषस्य तत्र रागादिकं तत्रापि अस्ति चेत् तदानीं विष्णुलोके आगत्य भोगान् भुक्त्वा आदिशब्दः वर्तते कुत्र, विष्णुलोकादीन् अवाप्य अथवा विष्णुलोकादीन् अवाप्य इति अस्ति। विष्णुलोकम् आगच्छति, आदि अनन्तरं प्रजापतिलोकम् इन्द्रलोकम् एवं क्रमेण अधः ये लोकाः निर्दिष्टाः सर्वत्र गच्छति। सर्वत्रापि आगत्य तेष्वपि भोगान् भुक्त्वा अनन्तरं भूमौ सत्कुले जायते इति। इदमपि अस्माभिः तत्र द्रष्टव्यमस्ति। दृष्टं चेत् अयमर्थः तत्र सम्पूर्णतया अवगन्तुं शक्यते। अनेन शिवलोकापेक्षया विष्णुहिरण्यगर्भादिलोकानाम् अधोभावः स्पष्टीकृतः। पूर्वं यद् निर्दिष्टं तदत्र स्पष्टीकृतम्, अधोभावः वर्तते। एवं शिव विष्णुवादिलोकानाम् उपर्यधोभावः अस्मिन् अध्याये बहुधा प्रपञ्चितः। एवञ्च बहवः लोकाः सन्ति ब्रह्मलोके। एवमेव इदं तु सर्वं सूतसंहितायां स्कान्दे वर्तते। एवमेव शिवधर्मोत्तरे पाताललोकमारभ्य तपोलोकपर्यन्तं त्रयोदशलोकानाम् उपरिभावं पूर्वपूर्वलोकापेक्षया उत्तरोत्तरलोकस्य योजनसंख्यापुरस्सरं वर्णयित्वा तस्य कियान् विस्तारः वर्तते इति परिमाणमपि तत्र वर्णितं। परन्तु अधः आरभ्य उपरि गणना कृता। एवं वर्णयित्वा अनन्तरं सत्यलोकस्तपोलोकात् कोटिषट्कसमुच्छ्रितः इति ब्रह्मलोकस्य तपोलोकापेक्षया उपरिभावम् उक्त्वा अनन्तरञ्च ब्रह्मलोकात् विष्णुलोकः द्विगुणेन समुच्छ्रितः विस्तरेण तदर्थञ्च दिव्यभोगसमन्वितः। विष्णुलोकस्य वर्णनं
ब्रह्मलोकापेक्षा द्विगुणेन सः उच्छ्रितः वर्तते, उपरि वर्तते। एवञ्च तस्य भोगाः अर्धं विस्तरेण तदर्धञ्च दिव्यभोगसमन्वितः। नाम उच्छ्रयः एवं विस्तारः। विस्तरेण इति अस्ति, विस्तारेण इति कदाचित् स्यात्। विस्तारस्तु ब्रह्मलोकस्य अर्धभागः इति। दिव्यभोगसमन्वितः विष्णुलोकः। विष्णुलोकाच्च परतः श्रीमच्छिवपुरं महत्। नाम ब्रह्मलोकापेक्षया विष्णुपुरस्य किञ्चित् आधिक्यं वर्तते। तदपेक्षया अग्रे शिवपुरं वर्तते। श्रीमच्छिवपुरं महत् 32 कोटि विस्तीर्णं तदर्धेन समुच्छ्रितम्। अत्र विस्तारः उक्तः खलु, पूर्वमपि विस्तरेण इत्यस्य स्थाने विस्तारेण इत्येव वक्तव्यम्। एवञ्च कथं वर्तते, 32 कोटि विस्तीर्णं तदर्धेन समुच्छ्रितम्। 32 कोटिः इत्युक्ते तस्य अर्ध नाम 16 कोटि योजनं वा किमपि विशेषं योजनीयं, तदनुसारेण उच्छ्रितम् उपरि वर्तते तावत् दूरं। सूर्यायुत प्रतीकाशम्, आयुतशब्देन दशसहस्रसङ्ख्या उच्यते। 10,000 सूर्याणां युगपत् उदयो भवति चेत् किं स्यात्, कीदृशः प्रकाशः स्यात्, तादृशं वर्तते। तादृशः प्रकाशः तत्र वर्तते। सर्वकामार्थसिद्धिदम् अनेक आकार विन्यास रचना प्रतिशोभितम्। तत्र बहुविधाः आकार विन्यासाः सन्ति, अतीव वैचित्र्यं वर्तते। सर्वरत्नमयैः दिव्यैः तप्तजाम्बूनद प्रभैः सहस्रशतभौमैश्च तदष्टगुणभूमिकैः अप्सरोगणसङ्कीर्णैः सर्ववाद्यैः समन्वितैः गीतनृत्तरसोपेतैः अप्रमेयगुणान्वितैः विमानैः सर्वतो व्याप्तं ताराभिरिव चाम्बरम्। यथा अम्बरं नाम आकाशं ताराभिः व्याप्तमस्ति सर्वत्रापि, तद्वत् तस्मिन् शिवलोके अष्टगुणभूमिकैः विमानैः सर्वतो व्याप्तं। तत्र विमानानामेव एतत् वर्णनम्, एतत् सर्वम् अप्सरोगणसङ्कीर्णैः सर्ववाद्यसमन्वितैः गीतनृत्यादि एवं सर्वं विवरणं तत्र विशेषणं वर्तते। एवञ्च अष्टभूमिका युक्तविमानानि तादृशानि महान्ति गृहाणि तत्र सन्ति इति ज्ञायते। बहूनि सन्ति इत्यादिना शिवपुरवर्णनादिकं च कृत्वा अनन्तरं सिंहव्याघ्रमुखैः दिव्यैः गजवाजिमृगाननैः इत्यादिना प्रमथगणादिवर्णनं च कृत्वा, ओहो तत्र प्रमथाः शिवस्य ये अनुचराः भवन्ति ते तु एवं रीत्या सन्ति। केचित् सिंहमुखाः, व्याघ्रमुखाः, गजमुखाः, वाजिमुखाः एवं नानाविधरूपेण वर्तन्ते इत्यादिना प्रमथगणादिवर्णनं च कृत्वा तदनु विचित्रा भूमयस्तत्र वज्रवैडूर्यसुप्रभाः इत्यादिना तत्रत्य रम्यस्थलवर्णनं तत्र विद्यमानसुन्दरीजनवर्णनं च कृत्वा एतत् सर्वं कृत्वा तदनु उक्तं। तन्मध्ये सर्वतो भद्रं दिव्यमायतनं महत् एकं महत् गृहमर्तते। शुद्धस्फटिकसङ्काशं स्थानम् आद्यम् उमापतेः। उमापतेः स्थानमिदं। तत्र अस्ति भगवान् सोमः पूज्यमानो गणेश्वरैः सिद्धैश्च सर्वैः पूज्यमानः सः भगवान् वर्तते। सिद्धैश्च स्थानसम्प्राप्तैः। एते सर्वेपि तत् स्थानं प्राप्तवन्तः सन्ति। तैः ब्रह्म विष्णु अग्नि वायुभिः पूज्यमानः सः उमापतिः तत्र वर्तते। ईश्वरायतनस्य अग्रे श्रीमान् धर्मो व्यवस्थितः। ईश्वरस्य यत् गृहमस्ति तस्य साक्षात् पुरतः अग्रे धर्मः वर्तते। किञ्च दिनकृत्कोटिसङ्काशं, तदेव पूर्वमुक्तं सूर्यायुतप्रतीकाशम्, इदानीं कोटिसूर्यप्रतीकाशम् इति जातम्। स्थानम् आद्यम् उमापतेः सर्वकामसमायुक्तं, भोगोपकरणानि तत्र सन्ति। विशुद्धं नित्यम् अक्षयं सम्प्राप्य तत्पदं दिव्यम् अन्तःक्लेशविवर्जिताः, मानसक्लेशरहिताः। शोकातिगो मोदते स्वर्गलोके इति कठोपनिषदि आयाति।
तत्र शोकातिगः इत्यस्य मानसदुःखरहितः इति भाष्यकारेण व्याख्यानं कृतम्। बाह्यदुःखं नास्ति, परन्तु कदाचित् तारतम्यदर्शनेन मानसदुःखं तु भवेत्, तदपि नास्ति। स्वर्गादौपि शरीरदुःखं किमपि न स्यात्, परन्तु मानसदुःखस्य अस्ति सम्भावना। अत्र तु तदपि नास्ति इति उच्यते। अन्तः क्लेशविवर्जिताः सर्वज्ञाः सर्वगाः शुद्धाः सर्वे सर्वज्ञाः भवन्ति, परिपूर्णा भवन्ति च, एतादृशाः भवन्ति। विशुद्धकार्यकरणाः, तेषां शरीरम् इन्द्रियं सर्वमपि विशुद्धमस्ति। परमैश्वर्यसंयुताः, परमम् ऐश्वर्यं तैः प्राप्तं भवति। सदेहाश्च विदेहाश्च भवन्ति आत्मेच्छया पुनः। इदम् अत्रापि वर्ण्यते। सदेहाश्च विदेहाश्च, यदा अपेक्षा वर्तते इच्छन्ति चेत् तदानीं देहसहिताः भवन्ति, यदा मास्तु इति चिन्तयन्ति तदा देहरहिता अपि तत्र वासं कर्तुं शक्नुवन्ति। इदं ब्रह्मसूत्रेष्वपि निर्दिष्टमस्ति। यदा देहरहिताः भवन्ति तदा स्वप्ने यथा भोगः तादृशः भोगः भावे जाग्रद्वत् इति सूत्रम्। यदा देहसहिताः भवन्ति तदा किं वर्तते, जाग्रत् काले अस्माभिः यथा भोगः गृह्यते तद्वत् तत्र सूत्रं वर्तते। तन्वभावे सन्ध्यवदुपपत्तेः भावे जाग्रद्वत् इति सूत्रद्वयं वर्तते। एतत् दर्शनेन तत् सूत्रद्वयं स्मर्यते। सदेहाश्च विदेहाश्च भवन्ति आत्मेच्छया पुनः। ये सम्प्राप्ताः परं स्थानं ज्ञानयोगरताः नराः न तेषां पुनरावृत्तिः घोरसंसारमण्डले। एवञ्च पुनरावृत्तिर्नास्ति इति यत् श्रुतौ उक्तं तदेव पुराणेष्वपि अनया रीत्या इतोपि निर्दिष्टमस्ति। एतत् सर्वमपि भाष्यकारैः तत्र सङ्गृहीतं। प्रपञ्च्यते यश्च प्रपञ्च्यते इति। सङ्कल्पादेव तु तच्छ्रुतेः इत्यारभ्य अनावृत्तिशब्दात् इत्येवमन्तैः सूत्रैः सायुज्यादिपदं प्राप्तानां व्यापारो दर्शितः। इदं पश्चात् भवतु, अत्रैव स्थापयामः।